इदानीम् आरम्भं कुर्मः। गतदिवसस्य उत्तरं वर्गस्य आरम्भं कुर्मः। गतदिवसे वयं पञ्चतन्त्रस्य आरम्भं कथामुखस्य आरम्भं कृतवन्तः। तत्र सः राजा मतिमन्देभ्यः पुत्रेभ्यः दुःखितः भूत्वा तेषाम् अध्ययनविषये चिन्ताकुलः आसीत्। तर्हि कश्चन उक्तवान्, तत्र अन्तिमश्लोके वयं तत्र स्थितवन्तः, अनन्तपारं किल शब्दशास्त्रं स्वल्पं तथायुर्बहवश्च विघ्नाः सारं ततो ग्राह्यमपास्य फल्गु हंसेर्यथा क्षीरमिवाम्बुमध्यात् इति पर्यन्तं वयं ह्यः तस्मिन् अन्तिमवर्गे दृष्टवन्तः। अहं स्क्रीन् शेर् करिष्यामि। एतावत्पर्यन्तम् अस्माकं वर्गः आगतः आसीत्। अनन्तपारं किल शब्दशास्त्रं स्वल्पं तथायुर्बहवश्च विघ्नाः सारं ततो ग्राह्यम् अपास्य फल्गु हंसेर्यथा क्षीरमिवाम्बुमध्यात् इति। तत्र कश्चन उक्तवान्, एवमस्ति, कश्चन सुमतिर्नाम सचिवस्य वाक्यमिदं। सः एतद् उक्तवान्। तदत्र अस्ति, अग्रे गच्छामः। सः एवम् उक्तवान्, यदा एवं करणीयं भवति, इदानीं शब्दशास्त्रं तु अनन्तपारम् अस्ति, आयुः तु स्वल्पमस्ति, विघ्नाः अपि बहवः सन्ति, तर्हि ततः सारं ततः ग्राह्यम्, अर्थात् यद् अनावश्यकं निस्सारम् अस्सारं, फल्गु इत्यस्य अर्थः अस्सारं, ततः अपास्य सारं ग्राह्यम् इति उक्तवान् सः। कथम् इति उदाहरणेन सः हंसैः यथा क्षीरम्, अम्बुमध्यात् हंसैः यथा क्षीरं, यदा यदा हंसः यदा नीरम् अनन्तरं क्षीरं यदा स्थापयति, ततः केवलं क्षीरं स्वीकरोति, जलं त्यजति इव किं करणीयम् इति, तादृशम् इदानीं यद् आवश्यकम् अनिवार्यं तद् पठनीयम्, अन्यः सर्वं त्यक्तव्यम् इति तत्र सुमतिर्नाम मन्त्रिणा उक्तम्। तदनन्तरं सः अग्रे वदति, तदत्र अस्ति विष्णुशर्मा नाम ब्राह्मणः सकलशास्त्रपारङ्गमः छात्रसंसदि लब्धकीर्तिः इति। तस्य एकस्य परिचयं करोति तत्र। अत्र अतः एवं क्रियताम्, किं करणीयमिति, अत्र विष्णुशर्मा नाम कश्चन विप्रः अस्ति। सः कीदृशः? सः सकलशास्त्रपारङ्गतः, सर्वशास्त्रेषु निष्णातः। पुनः किमस्ति? छात्रसंसदि लब्धकीर्तिः। तद् बहु कठिनं कार्यमस्ति। छात्राणां मध्ये लब्धकीर्तिः इति अत्यन्तं कठिनं कार्यं, परन्तु एषः तादृशः। छात्राणां समूहे अस्य महती कीर्तिः अस्ति, अर्थात् छात्रसमूहे तस्य किं भवति, स्वीकारः अस्ति इत्यर्थः। तर्हि छात्रसंसदि, छात्राणां समूहे लब्धकीर्तिः सः। तस्मै समर्पयतु एतान् बालकान् तस्मै समर्पयतु इति उक्तवान्। सः नूनं द्राक् प्रबुद्धान् करिष्यति इति उक्तवान्। सः निश्चयेन किं करोति? सः निश्चयेन एतान् द्राक् इति शब्दः करिष्यति इति। सः एतान् बालकान् प्रबुद्धान् करिष्यति इति। स राजा तदाकर्ण्य विष्णुशर्माणम् आहूय प्रोवाच,
राजा एतत् श्रुतवान्, तस्य आनन्दः जातः। अमरशक्तिः राजा, अमरशक्ति तत् श्रुत्वा झटिति एव विष्णुशर्माणम् आहूय तम् अवदत्। तं किम् अवदत्? मम कृपया यदि अनिवार्यमस्ति चेत् सन्देशान् प्रेषयतु, अन्यथा कृपया सन्देशान् न प्रेषयतु। स राजा तदाकर्ण्य विष्णुशर्माणम् आहूय प्रोवाच, भो भगवान्, मद अनुग्रहार्थम् एतान् अर्थशास्त्रं प्रति द्राक् यथा अनन्यसदृशान् विदधासि तथा कुरु, तदा अहं त्वां शासनशतेन योजयिष्यामि इति किञ्चित् लोभं दर्शितवान् राजा। किमुक्तवान् सः? एतद् अमरशक्ति एतत् श्रुत्वा आनन्दितः जातः। विष्णुशर्माणम् आहूतवान्। विष्णुशर्माणम् आहूय प्रोवाच, कथितवान्। किमुक्तवान्? भो भगवन्, भो पूज्य, मत अनुग्रहार्थं, मम अनुग्रहाय, यदा अहं बहु दुःखितः अस्मि, मम एते पुत्राः तु किमपि न पठन्ति, दुःखितः इति कृत्वा सः वदति, मद अनुग्रहार्थम् एतान् अर्थशास्त्रं प्रति द्राक्, शीघ्रम् झटिति, द्राक् इत्युक्ते झटिति, यथा अनन्यसदृशान् विदधासि। अनन्यसदृशान् विदधासि इत्युक्ते अन्ये तादृशाः न भवेयुः, तादृशम् इत्युक्ते तत्र कीदृशं भवति? अत्यन्तं कुशलाः यदा भवेयुः, अत्यन्तं कुशलाः यथा भवेयुः तथा, तदेव अनन्यसदृशान्, न अन्यसदृशान्, अत्यन्त कुशलान् तथा भवेत् इति, सदृशान् विदधासि, करोति इति, विदधासि इति विदधाति इति, त्वं विदधासि इति, अर्थात् भवान् तथा करोति, तथा करोतु इति, विदधातु इति, विदधासि तथा कुरु, तदा अहं त्वां शासनशतेन योजयिष्यामि इति उक्तवान्। अहम् एवं करिष्यामि भवते, भवतः कृते अहं ग्रामशतस्य अधिकारदानं करोमि इति उक्तवान्। तदेव शासनशतेन योजयिष्यामि, शासनशतेन योजयिष्यामि इत्युक्त्वा, इत्युक्ते अहम् एवं करिष्यामि, ग्रामशतस्य किं करिष्यामि? अधिकारदानेन भवन्तं सम्मानयामि। केवलं मम पुत्राणां यदि एवं करोति चेत् इति, तत्र पारितोषिकरूपेण ग्रामशतं तुभ्यं प्रदास्यामि इति, ग्रामशतं तुभ्यं प्रदास्यामि इति सः उक्तवान्। एतत्तु महान् मोहः अस्ति, अर्थात् इदानीं यदा किञ्चित् प्राप्नोति इति अस्ति चेत् महान् उत्साहः भवति कस्यापि। इदानीं द्रव्यं प्राप्नोति चेत् सः जनः किं न करिष्यति इति। परन्तु एषः आचार्यः तथा नासीत्। एतस्य किञ्चित् महत्त्वम्, एतस्य किञ्चित् वैशिष्ट्यम्, एषः कश्चन किञ्चित् भिन्नं चिन्तयति, तस्य लोभः नास्ति। सः सत्वरम् उक्तवान्। अथ विष्णुशर्मा तं राजानम् ऊचे। विष्णुशर्मा राजानम् उद्दिश्य एवं कथितवान्। किं कथितवान् इति चेत्, विष्णुशर्मा तं राजानम् ऊचे इति, ऊचे इत्युक्ते अत्र अवदत् इत्यर्थः। तर्हि सः किम् उक्तवान् इति वयं पश्यामः। इदानीं सः एवम् उक्तवान्, भो राजानम् ऊचे, देव श्रूयतां मे तथ्यवचनम्। अहं यद् वदामि तत् सत्यमेव वदामि। तथ्यवचनं नाम सत्यवचनं। श्रूयतां मे तथ्यवचनं। नाहं विद्याविक्रयं शासनशतेनापि करोमि इति। नाहं विद्याविक्रयं, किं विद्याविक्रयं शासनशतेनापि न करोमि। अर्थात् अहं किं न करोमि? अहं विद्याविक्रयं न करोमि। विद्याविक्रये मम रुचिः नास्ति। तद्
तद् किमस्ति शासन किं वदति श्रूयतां तथ्यवचनं नाहं विद्याविक्रयं शासनशतेनापि करोमि इति उक्तवान् सः विद्याविक्रयं न करिष्यामि पुनरेतास्तव पुत्रान् मासषट्केन यदि नीतिशास्त्रज्ञान् न करोमि ततः स्वनामत्यागं करोमि इति उक्तवान् सः एकं चैलेंज इति सः स्वीकरोति सः किं वदति पुनरेतान् तव पुत्रान् मासषट्केन अहं षण्मासेन किं करिष्यामि एतान् तव पुत्रान् षण्मासेन अहं किं करिष्यामि अहं नीतिशास्त्रकोविदान् करिष्यामि इति वदति नीतिशास्त्रज्ञान् पुत्रान् मासषट्केन नीतिशास्त्रनिपुणान् करोमि यदि तन्न भवति तदेव मासषट्केन यदि नीतिशास्त्रज्ञान् न करोमि ततः स्वनामत्यागं करोमि इति नामत्यागं करोमि इत्युक्ते कः आशयः अहम् एतं राज्यं त्यक्त्वा अहं गच्छामि इत्यर्थः अहम् एतं राज्यमेव त्यक्त्वा इतः गच्छामि इति आशयः अर्थात् नामत्यागं करोमि इत्यस्य आशयः सः इत्युक्ते अहं यदि तथा न करिष्यामि तर्हि मम नामत्यागं करिष्यामि इत्यर्थः एकनिमेषः मधुकर भवान् ऑडियो ऑफ करोतु वीडियो ऑन स्थापयितुं शक्नोति तर्हि अहं मम छात्राणां मुखानि द्रष्टुं शक्नोति ये पठन्ति इति तेन किञ्चित् ममापि उत्साहः भवति मम परिचितं मुखानि अहं पश्यामि मम आनन्दः अन्यथा अहं कंप्यूटर पुरतः कथाकथने पुरतः जनाः अपेक्षिताः अन्यथा यन्त्रं प्रति कथां कथयति चेत् तस्य नेचुरल इफेक्ट न भवति क्षम्यतां मध्ये तर्हि कथायाः अग्रे गच्छामः वयं किं वदति देव श्रूयतां किं श्रूयतां मे तथ्यवचनं नाहं विद्याविक्रयं शासनशतेनापि करोमि पुनः एतान् तव पुत्रान् मासषट्केन यदि नीतिशास्त्रज्ञान् न करोमि ततः स्वनामत्यागं करोमि इति तदेव सः तस्य चैलेंज अस्ति अर्थात् इदानीम् अहम् एतत् कर्तुं न शक्नोमि तर्हि अहं मम नामत्यागं करिष्यामि इति उक्तवान् तदनन्तरं पुनः अग्रे तत्र पुनः किं वदति सः किं बहुना श्रूयतां मम सिंहनाथः इति वदति सः किं बहुना अहम् अधिकं किमपि न वदामि मम एतं सिंहनादं शृणोतु भवान् इति वदति किं वदति सः किं बहुना श्रूयतां मम एषः सिंहनादः सः प्रतिज्ञां करोति सः तस्य एक शिक्षकस्य वस्तुतः गुणः अस्ति सः वदति नाहम् अर्थलिप्सुः ब्रवीमि अर्थलिप्सु इत्युक्ते अर्थे यस्य महती इच्छा अर्थे लिप्सा यस्य अस्ति सः अर्थलिप्सु इति अस्ति अर्थलिप्सु इत्युक्ते धनमोही इत्यर्थः अहं न अर्थलिप्सुः भवामि अहं धनलोलुपः नास्मि पुनः किं वदति मम 80 वर्षस्य व्यावृत्त सर्वेन्द्रियार्थस्य न किञ्चित् अर्थेन प्रयोजनम् इति वदति सः मम अहमधुना तस्य आशयः कः मम 80 वर्षस्य मम अहमिदानीम् 80 वर्षीयः व्यावृत्त सर्वेन्द्रियार्थः मम कस्यापि इदानीं कस्मिन्नपि विषये मम इन्द्रियसुख अपेक्षा नास्ति तदेव सर्वेन्द्रियार्थस्य इति सर्वेन्द्रियार्थस्य व्यावृत्तः सर्वेन्द्रियार्थः यस्य सः व्यावृत्त सर्वेन्द्रियार्थः तस्य अर्थात् मम सर्वेषामपि इन्द्रियाणाम् इदानीं कस्मिन्नपि अर्थे रुचिः नास्ति सर्वदा निवृत्तः अस्मि अहम् इति पूर्णरूपेण तत्र अहं संयम इन्द्रियः अस्मि व्यावृत्त सर्वेन्द्रियार्थस्य न अर्थात् अहं धनलोलुपः नास्मि अहम् अधुना
अशीतिवर्षीयः मम इन्द्रियसुखापेक्षा उपशान्ता अस्ति। इदानीं पुनः न किञ्चित् अर्थेन प्रयोजनम्, न किञ्चित् अर्थेन प्रयोजनम् इति। मम अर्थेन किमपि प्रयोजनं नास्ति, किञ्चिदपि प्रयोजनं नास्ति। परन्तु त्वत्प्रार्थना सिद्ध्यर्थं सरस्वती विनोदं करिष्यामि इति। पश्यतु, एकः नवीनः शब्दः तत्र अस्ति। तत्र अस्ति मम धने अतः केवलं भवतः अपेक्षापूरणार्थं त्वत्प्रार्थना सिद्ध्यर्थं किं करिष्यामि? सरस्वती विनोदं करिष्यामि इति वदति। अर्थात् किं? सरस्वती विनोदं नाम विद्याशक्ति प्रदर्शन रूपं कौतुकं करिष्यामि इत्यर्थः। विद्या प्रदर्शन विद्याशक्ति प्रदान रूपं किं करिष्यामि? कौतुकं करिष्यामि इति। सरस्वती विनोदं करिष्यामि इति। वस्तुतः सरस्वती कार्यम् इत्युक्ते विद्या इति विनोदमेव भवेत्, विनोदरूपेण तत् करणीयं भवति। सरस्वती विनोदं करिष्यामि। तल्लिख्यताम् अद्यतनो दिवसः, तल्लिख्यताम् अद्यतनो दिवसः। अद्यतनदिवसस्य भवान् सूचनां यदा लिखित्वा स्थापयतु। तल्लिख्यताम् अद्यतनं दिवसः। यदि अहं षण्मासाभ्यन्तरे तव पुत्रान् नयशास्त्रं प्रति अनन्यसदृशान् न करिष्यामि, ततो न अर्हति देवो देवमार्गं संदर्शयितुम् इति। तर्हि सः वदति, प्रतिज्ञां करोति। सः किं प्रतिज्ञां करोति? सः वदति, भवान् एतं दिवसं लिखित्वा स्थापयतु। अद्यतनं किमपि लिखतु भवान्। इतः षण्मासाभ्यन्तरे यदि अहं षण्मासाभ्यन्तरे तव पुत्रान् नयशास्त्रं नाम नीतिशास्त्रविषये तथा कुशलान् करिष्यामि यत् तत्सदृशाः अन्ये केऽपि न भवेयुः। तदेव वदति, पुत्रान् नयशास्त्रं प्रति अन्यसदृशान् करिष्यामि। यदि कर्तुम् अहं न शक्ष्यामि, यदि न करिष्यामि, तर्हि किं भवति? सः वदति, यदि अहम् एवं न करिष्यामि तर्हि भवान् ततो नार्हति, करिष्यामि ततो नार्हति। अत्र पुनः किमर्थं? भवान् मम किं करोतु? देवमार्गं सन्दर्शयतु। भवान् देवमार्गं सन्दर्शयितुम् अर्हति इति। तत्र किं कथनस्य आशयः? देवमार्गम् इत्युक्ते यमालयगमनमार्गम् इत्यर्थः। अर्थात् यदि एवम् अहं न करिष्यामि तर्हि भवान् मह्यं किं करोतु? मृत्युदण्डं ददातु इति। अरे, शिक्षकस्य प्रचण्ड आत्मविश्वासः, शिक्षकस्य महान् आत्मविश्वासः एषः। कमपि ददातु मह्यम्, अहं दर्शयामि एतत् इति। सामान्यतः शिक्षकाः एवं वदन्ति, अरे मम पुरतः सर्वदा संस्कृतं पठितुम् एतादृशाः छात्राः आगच्छन्ति, तान् अवबोधयितुमेव कष्टं भवति इति। परन्तु एवं पश्यतु कथं वदति सः, षण्मासाभ्यन्तरे अहं कर्तुं न शक्ष्यामि तर्हि मम मरणात् मां डिस्मिस् करोतु, सस्पेण्ड् करोतु इति न वदति। साक्षात् वदति, मम मृत्युदण्डं ददातु इति। कम् उद्दिश्य वदति? राजानम् उद्दिश्य वदति। राजा निग्रहाधिकारी अस्ति, निग्रहाधिकारः अस्ति तस्य। तम् उद्दिश्य सः वदति, भवान् चिन्ता मा करोतु, भवान् मह्यं मृत्युदण्डं ददातु, अहं स्वीकर्तुं सिद्धः इति सः वदति। तर्हि तादृशम् उक्तवान् सः, तस्य प्रचण्ड आत्मविश्वासः। अग्रे, अथ असौ राजा तां ब्राह्मणस्य असम्भाव्यां प्रतिज्ञां श्रुत्वा स सचिवः प्रहृष्टः विस्मयान्वितः तस्मै सादरं तान् कुमारान् समर्प्य परां निर्वृतिम् आजगाम इति। परां निर्वृतिम् आजगाम, अत्यन्तम् आनन्दम् अनुभूतवान्। परन्तु कम् आरम्भं पश्यतु। अथ असौ राजा ताम् असम्भाव्यां प्रतिज्ञां श्रुत्वा, राज्ञः, राजा पिता अस्ति, एतेषां मूर्खबालकानां पिता, तथापि सः चिन्तयति एतस्य विष्णुशर्मणः प्रतिज्ञा तु असम्भाव्या अस्ति। कारणम् एतावन्तः शिक्षकाः आगत्य अत्र प्रयत्नं कृत्वा निरसिताः, पराजिताः। एषः वदति मृत्युदण्डं ददातु इति। तर्हि राजा तं ब्राह्मणस्य असम्भाव्यां प्रतिज्ञां श्रुत्वा,
ब्राह्मणस्य असंभाव्यां प्रतिज्ञां श्रुत्वा स सचिवः प्रहृष्टः सचिवैः सह सचिवः अपि आसीत् पार्श्वे सचिवेन सह प्रहृष्ट्वा विस्मयान्वितः किञ्चित् विस्मयः अपि आगतः मनसि अर्थात् केवलम् एवं नास्ति किञ्चित् आश्चर्यमपि अभवत् आश्चर्येण विस्मयान्वितः भूत्वा तस्मै सादरं तान् कुमारान् समर्प्य परां निर्वृत्तिम् आजगाम इति अर्थात् स्वपुत्रान् आदरपूर्वकं विष्णुशर्मणे समर्पितवान् इत्यर्थः ततः अपगतचिन्तः सः अपगतचिन्तः कः तस्य चिन्ता इदानीं निर्गता तदेव तत्र वदति निर्वृत्तिम् आजगाम इति अर्थात् परां निर्वृत्तिं महत् सुखम् अनुभूतवान् सः इदानीम् अग्रे विष्णुशर्मणापि तान् आदाय तदर्थं किं कृतवान् मित्रभेद मित्रप्राप्ति काकोलूकीय लब्धप्रणाश अपरीक्षितकारकाणि चेति पञ्चतन्त्राणि रचयित्वा पाठिताः ते राजपुत्राः सः किं कृतवान् विष्णुशर्मा तान् राजकुमारान् स्वस्य वासस्थानम् अनयत् स्वगृहं प्रति अनयत् तत्र तेषां निमित्तं तान् पाठयितुम् अपरं किञ्चित् उपायं स्वीकृतवान् तस्य नाम अस्ति तस्य कृते पञ्चतन्त्राणि रचयामास तस्य नाम किमस्ति प्रथमं मित्रभेद मित्रप्राप्ति काकोलूकीय लब्धप्रणाश अपरीक्षितकारकाणि चेति पञ्चतन्त्राणि रचयित्वा एतानेव पञ्चतन्त्रमिति वयं वदामः मित्रभेदः मित्रप्राप्ति काकोलूकीयं लब्धप्रणाशः अपरीक्षितकारकम् इति पञ्चतन्त्राणि रचयित्वा ते राजपुत्राः पाठिताः तेषां तान् अपाठयत् इत्यर्थः तान् राजपुत्रान् अपाठयत् ते अपि तानि अधीत्य अर्थात् तानि तन्त्राणि अधीत्य मासषट्केन यथोक्ताः संवृत्ताः इत्युक्ते पूर्वं यथा यथा सः प्रतिज्ञां कृतवान् विष्णुशर्मा तथा संवृत्ताः ततः प्रभृति एतत् पञ्चतन्त्रकं नाम नीतिशास्त्रं बालावबोधनार्थं भूतले प्रवृत्तम् इति तदा आरभ्य एतत् पञ्चतन्त्रकं नाम नीतिशास्त्रम् एतत् नीतिशास्त्रं बालावबोधनार्थं बालानाम् अवबोधनाय वस्तुतः वयं तत्र बालाः न उपविष्टाः परन्तु वयं ये पठन्ति ते सर्वे बालाः तत्र बालावबोधनार्थं बालकान् पाठयितुं भूतले प्रवृत्तम् इति अर्थात् सर्वैः बालकैः एतत् पठनीयमेव भवति कारणम् एतद् अस्माकं संस्कृतिः अस्ति अत्र बालावबोधनार्थं भूतले प्रवृत्तं किं बहुना तस्य फलश्रुतिं प्रतिपादयति किमस्ति अस्य फलश्रुति अधीते य इदं नित्यं नीतिशास्त्रं शृणोति च न पराभवमाप्नोति चक्रादपि कदाचन इति अर्थात् यः नित्यमिदम् अधीते नित्यम् एतत् इदं नीतिशास्त्रं शृणोति अधीते शृणोति च अर्थात् प्रतिदिनं यः एतत् पञ्चतन्त्रकं नाम नीतिशास्त्रं यः शृणोति अनन्तरम् अधीते अध्ययनं करोति सः कदाचन शक्रादपि कदाचन पराभवं न आपनोति इत्यर्थः इन्द्रादपि तस्य पराजयः न भवति तादृशः भवति तादृशः दृढः भवति वाग्मी भवति अनन्तरं सः नीतिशास्त्रं पूर्णं जानीयात् अर्थात् तस्य अनन्य सदृशः स्यात् इत्यर्थः तदेव पराभवमाप्नोति शक्रादपि कदाचन इति कथामुखम् अर्थात् एतद् एषः भागः पञ्चतन्त्रस्य कश्चन भागः कथामुखम् इति अस्ति एतद् वस्तुतः विष्णुशर्मणा कृत पञ्चतन्त्रस्य भागः नास्ति इति श्रूयते एतत् केवलं पञ्चतन्त्रस्य एका अवतारिका केनापि अन्येन योजितमपि स्यात्
कारण कथामुखमस्ति। इतः परम् अग्रे कथामुखसमाप्ति अनन्तरं साक्षात् पञ्चतन्त्रस्य आरम्भः भवति। इतः मित्रभेदः इति प्रथमतन्त्रस्य आरम्भः भवति। तेन कारणेन एतावत्पर्यन्तं पञ्चतन्त्रस्य कथामुखमस्ति। अर्थात् एतस्य किं वदामः पूर्वभूमिका पञ्चतन्त्रस्य कथं किमर्थं कथम् उत्पत्तिः इति अत्र प्रतिपादितमस्ति। एतत् प्रतिपादनानन्तरं पुनः अग्रे अग्रे पुनः गच्छति। तत्र किं मित्रभेदः इति तत्र प्रथमः अध्यायः, प्रथमं तन्त्रम् इति मित्रभेदः। इदानीं कथानाम् आरम्भः भवति। क्षम्यतां महोदय, वस्तुतः अधुना नवीनः पाठः आरभ्यते, अतः मध्ये खण्डितः न भवतु इति इच्छया अधुना अस्य प्रथमखण्डस्य अपि निमिषद्वयम् अवशिष्टं वर्तते। अतः अधुना अहम् एतत् अस्य एण्ड् करोमि, अनन्तरं पुनः आरम्भं कुर्मः, यतोहि मध्ये खण्डः न भवेत्। अस्तु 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 भवन्तः सर्वे इदानीम् एतत् लिङ्क् वयं डिस्कनेक्ट् कुर्मः। एतत् सत्वरं पुनः भवन्तः पुनरायान्तु, ततः आरम्भं कुर्मः। अस्तु, सत्वरमेव आगच्छन्तु, एकनिमेषे वयं पुनः। रैट् रैट् ओके।